CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 77, षष्ठः पाठः। सः एव महान् चित्रकारः। चित्रे राष्ट्रपतिभवनमपि अस्ति। तस्य उपरि त्रिवर्णः ध्वजः दृश्यते। आकाशः स्वच्छः अस्ति। उद्यानस्य चित्रम् उपरि प्रदर्शितम्। एतत् राष्ट्रपतिभवनस्य परिसरे विद्यमानम् अमृत उद्यानम् अस्ति। अत्र शताधिकप्रकारकाणि पाटलपुष्पाणि सन्ति। सामान्यतः 5,000,000 ऋतुपुष्पाणि च सन्ति। रमणीयः निसर्गः विविधैः वर्णैः सर्वेषां चित्तम् आकर्षति। तादृशानां वर्णानां परिचयम् अस्मिन् पाठे प्राप्नुमः। पृष्ठसङ्ख्या 78। चित्रे एकः वृक्षः अस्ति। केचन खगाः तत्र तिष्ठन्ति। वृक्षस्य अधोभागे पाषाणे एकः वानरः कूर्दति। सरोवरः अपि अस्ति। सरोवरस्य तटे एकः सिंहः, एकः गजश्च चलति। शिक्षकः: वयम् अत्र किं किं पश्यामः? श्रद्धा: सर्वत्र विविधानि पुष्पाणि, हरितानि पर्णानि, खगाः, जन्तवः च सन्ति इति पश्यामः। शिक्षकः: सत्यम्, एवमेव तेषां वर्णाः अपि विविधाः। यथा श्रद्धा वदति, हरितानि पर्णानि इति। अत्र पर्णस्य कः वर्णः? छात्राः सर्वे: हरितः। श्रद्धा: अत्र वृक्षस्य उपरि शुकः अस्ति। सः अपि हरितवर्णेन शोभते। शिक्षकः: श्रद्धे, तव इष्टवर्णः हरितः इति चिन्तयामि, अतएव हरितवर्णम् एव पश्यसि खलु? मेधा: आचार्य, अत्र काकः अपि अस्ति यस्य वर्णः कृष्णः। एवं पिकस्य अपि वर्णः कृष्णः। शिक्षकः: आम्, उत्तमं निरीक्षणं भवत्याः। छात्राः पश्यन्तु, अत्र पुष्पाणि अपि सन्ति। मनीष, पश्यतु जपापुष्पं। वदतु, अस्य वर्णः कः? मनीषः: रक्तवर्णः आचार्यः। शुकस्य चञ्चुः अपि रक्तवर्णा। पाटलपुष्पम् अपि रक्तवर्णेन युक्तम्। शिक्षकः: शोभनम्। चित्रवर्णाः शुकाः अपि अत्र सन्ति इति जानन्ति किम्? आदित्यः: आचार्य, ते कीदृशाः भवन्ति? वयं द्रष्टुम् इच्छामः। पृष्ठसङ्ख्या 79। चित्रे एकः वृक्षः अस्ति। वृक्षे केचन खगाः तिष्ठन्ति। वृक्षे फलानि अपि सन्ति। सरोवरस्य तटे अजशावकाः सन्ति। शशशावकाः अपि सन्ति। सरोवरस्य जले केचन हंसाः अपि सन्ति। एकः इन्द्रधनुषः अपि चित्रे अस्ति। शिक्षकः: तादृशान् शुकान् वयं प्रायः जन्तुशालायां पश्यामः। तेषां पक्षः नीलाः, पीताः, रक्ताः च भवन्ति। मञ्जुलः: आचार्य, पाटलपुष्पाणि अपि विविधवर्णयुक्तानि भवन्ति। मम उद्याने पीतवर्णानि, श्वेतवर्णानि, नीललोहितवर्णानि, केसरवर्णानि च पाटलपुष्पाणि सन्ति। शिक्षकः: उत्तमम्। पश्यन्तु, हंसः श्वेतः, तथा अन्ये के श्वेतवर्णाः? मेधा: आचार्य, बकः, शशः च, तथा भवतः प्रावारकम् अपि श्वेतम्। शिक्षकः: आम्, सम्यक्। सर्वे स्वस्य अन्येषां च वस्त्राणां वर्णान् अवलोकयन्तु। मञ्जुलः: आचार्य, इन्द्रधनुः तु बहुवर्णमयं खलु? तत्र 7 वर्णाः भवन्ति। शिक्षकः: आम्, सर्वः अपि निसर्गः बहुवर्णमयः। तेन संसारः सुन्दरः। वर्णैः एव अस्माकं जीवनमपि मनोरमं भवति। तत्र वर्णयोजकः चित्रकारः कः इति जानन्ति किम्? सर्वे उच्चैः: परमेश्वरः, परमेश्वरः। शिक्षकः: आम्, स एव महान् चित्रकारः। पृष्ठसङ्ख्या 80। वयं शब्दार्थान् जानीमः। तालिका: शब्दः, अर्थः, हिन्दी, इंग्लिश, मातृभाषया अर्थं लिखन्तु। हरितानि, हरितवर्णानि, हरे रंग के, ग्रीन, रिक्तस्थानं,
पर्णानि, पत्राणि, पत्ते, लीव्स। जन्तवः, प्राणिनः, प्राणी, एनिमल्स, रिक्तस्थानं। खगाः, पक्षिणः, पक्षी, बर्ड्स, रिक्तस्थानं। वर्णमयः, वर्णयुक्तः, रंगीन, कलरफुल, रिक्तस्थानं। शुकः, कीरः, तोता, पैरट, रिक्तस्थानं। इष्टवर्णः, प्रियवर्णः, इष्टरंग, फेवरेट कलर, रिक्तस्थानं। काकः, वायसः, कौवा, क्रो, रिक्तस्थानं। पिकः, कोकिलः, कोयल, कुक्कू, रिक्तस्थानं। जपापुष्पं, जपापुष्पं, गुड़हल, हिबिस्कस, रिक्तस्थानं। चंचुः, खगतुण्डः, चोंच, बीक, रिक्तस्थानं। रक्तः, रक्तवर्णः, लाल, रेड, रिक्तस्थानं। नीलः, नीलवर्णः, नीला, ब्लू, रिक्तस्थानं। पीतः, पीतवर्णः, पीला, येलो, रिक्तस्थानं। पक्षः, पक्षसमूह, पंख, विंग, रिक्तस्थानं। जंतुशाला, जंतुशाला, चिड़ियाघर, जू, रिक्तस्थानं। पाटलपुष्पं, पाटलपुष्पं, गुलाब, रोज, रिक्तस्थानं। श्वेतं, शुक्लवर्णः अथवा धवलवर्णः, श्वेत अथवा शुक्ल, वाइट, रिक्तस्थानं। नीललोहितं, नीललोहितं, जामुनी, पर्पल, रिक्तस्थानं। केसरं, केसरवर्णः, केसरिया, सैफ्रॉन, रिक्तस्थानं। पाटलं, पाटलवर्णः, गुलाबी, पिंक, रिक्तस्थानं। हंसः, मरालः, हंस, स्वान, रिक्तस्थानं। बकः, बकः, बगुला, क्रेन, रिक्तस्थानं। शशः, शशकः, खरगोश, रैबिट, रिक्तस्थानं। प्रावारकं, प्रावारः, कोट, कोट, रिक्तस्थानं। पृष्ठ संख्या 81। वयम् अभ्यासं कुर्मः। संख्या 1। पाठस्य आधारेण प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क. श्रद्धा सर्वत्र किं पश्यति? ख. शुकः केन वर्णेन शोभते? ग. श्रद्धायाः इष्टवर्णः कः? घ. कः महान् चित्रकारः? ङ. आदित्यः कान् द्रष्टुम् इच्छति? संख्या 2। पाठस्य आधारेण प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। क. आचार्यस्य प्रावारकस्य वर्णः कः? ख. कुत्र विविधेषु वर्णेषु पाटलपुष्पाणि सन्ति? ग. किं बहुवर्णमयम् इति मञ्जुलस्य अभिप्रायः? घ. चित्रवर्णशुकाः कीदृशाः भवन्ति? ङ. कस्य कस्य वर्णः कृष्णः? संख्या 3। उचितवर्णेन सह शब्दं योजयन्तु। चित्रे केचन विविधवर्णयुक्ताः बिन्दवः सन्ति। तालिका: रक्तवर्णः, नीलवर्णः, कृष्णवर्णः, हरितवर्णः, पीतवर्णः, श्वेतवर्णः, पाटलवर्णः, नीललोहितः। वर्णबिन्दुना सह आत्मना मेलनं कुर्वन्तु। पृष्ठ संख्या 82। संख्या 4। राष्ट्रध्वजस्य समुचितैः वर्णैः अधः प्रदत्तेषु वाक्येषु रिक्तस्थानानि पूरयन्तु। चित्रे एकः त्रिवर्णः ध्वजः अस्ति। मध्ये चक्रः नीलवर्णः अपि अस्ति। क. उपरि रिक्तस्थानं वर्णः अस्ति। ख. मध्ये रिक्तस्थानं वर्णः अस्ति। ग. अधः रिक्तस्थानं वर्णः अस्ति। घ. ध्वजस्य केन्द्रे रिक्तस्थानं वर्णः अस्ति। संख्या 5। प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क. केशानां वर्णः कः? ख. आकाशस्य वर्णः कः? ग. कदलीफलस्य वर्णः कः? घ. तृणस्य वर्णः कः? ङ. महिषस्य वर्णः कः? च. मयूरस्य वर्णः कः? संख्या 6। रेखाचित्रेषु निर्दिष्टान् वर्णान् पूरयन्तु। शुकस्य चित्रमस्ति। पाटलपुष्पस्य चित्रमस्ति। पाटलः। वस्त्रस्य चित्रमस्ति। नीलः।
पुष्पस्य चित्रमस्ति रक्तः, फलस्य चित्रमस्ति केसरः, गवेः चित्रमस्ति श्वेतः, कदलीफलस्य चित्रमस्ति पीतः, काकस्य चित्रमस्ति कृष्णः। पृष्ठसङ्ख्या 83। योग्यताविस्तरः। सायङ्काले त्वम्बरकोणे नित्यं वयं प्रकृत्यां वर्णान् पश्यामः। एतत् पद्यं सर्वेषां वर्णानां रचयिता भगवान् परमेश्वरः एव इति भावं प्रकटयति। सायङ्काले त्वम्बरकोणे विलखति प्रकृतिर्वर्णचयम्, रक्तं पीतं श्वेतं चित्रं नीलं शबलितदृग्विभवम्, वर्णविचित्रं गगनं दृष्ट्वा बालाः सर्वे तुष्यन्ति, द्रष्टुं सर्वं तस्य समीपं विहगाः विविधाः गच्छन्ति, प्रतिनिमिषं स हि वर्णविशेषः नव्यं रूपं प्राप्नोति, गन्धर्वाणां मन्दिरमित्यपि सर्वे मर्त्याः कथयन्ति, प्रतिदिनमेवं गगने सायं रचिता वर्णाः केनैते, तुभ्यं सर्वकलाकाराणां नायक भगवन् नमो नमः, नायक भगवन् नमो नमः। कल्लड़ी कृष्णमूर्तिः। पृष्ठसङ्ख्या 84। अमरकोशे वर्णानां वर्गीकरणं धीवर्गः। शुक्लशुभ्रशुचिश्वेत विशदश्वेतपाण्डराः, अवदातः सितो गौरो वलक्षो धवलोऽर्जुनः। शुक्लः शुभ्रः शुचिः श्वेतः विशदः श्वेतः पाण्डरः, अवदातः सितः गौरः वलक्षः धवलः अर्जुनः। हरिणः पाण्डुरः पाण्डुरीशत् पाण्डुस्तु धूसरः, कृष्णे नीलासितश्याम कालश्यामलमेचकाः। हरिणः पाण्डुरः पाण्डुः ईषत्पाण्डुः धूसरः कृष्णः, नीलः असितः श्यामः कालः श्यामलः मेचकः। पीतो गौरो हरिद्राभः पलाशो हरितो हरित्, लोहितो रोहितो रक्तः शोणः कोकनदच्छविः। पीतो गौरो हरिद्राभः पलाशो हरितो हरित्, लोहितो रोहितो रक्तः शोणः कोकनदच्छविः। पीतः गौरः हरिद्राभः पालाशः हरितः हरित्, लोहितः रोहितः रक्तः कोकनदच्छविः। अव्यक्तरागस्त्वरुणः श्वेतरक्तस्तु पाटलः, श्यावः स्यात् कपिशो धूम्रधूमलौ कृष्णलोहिते। रक्तोत्पलाभः शोणः, अव्यक्तरागः ईषद्रक्तः अरुणः, श्वेतरक्तः पाटलः, श्यावः कपिशः धूम्रः धूमलः कृष्णलोहितः। कडारः कपिलः पिङ्गपिशङ्गौ कद्रूपिङ्गलौ, चित्रं किर्मीरकल्माषशबलैताश्च कर्बुरे। कडारः कपिलः पिङ्गः पिशङ्गः कद्रुः पिङ्गलः चित्रं, किर्मीरः कल्माषः शबलः कर्बुरः विचित्रवर्णः। पृष्ठसङ्ख्या 85। परियोजनाकार्यं। पाटलपुष्पस्य चित्रं पाटलं, गन्धपुष्पं, सूर्यकान्तिः, कमलं, चम्पकः, कर्णोरः, अपराजिता, जपाकुसुमं, मल्लिका। उपरितनानां चित्राणां नामानि वर्णाः च के इति अभिजानन्तु लिखन्तु च। कक्षायां विद्यमानानां 10 वस्तूनां नामानि वर्णान् च अभिजानन्तु लिखन्तु च। षष्ठः पाठः समाप्तः। शृण्वन्तः आसन् षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चंचल कुमारी, ध्वन्याङ्कनं मंजू कुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी, एवञ्च प्रस्तुतिः CIET
NCERT, नवदेहली, भारतम।